ओम अस्य श्री बटुक भैरव कवचराजस्य भैरव ऋषिरनुष्टुप् छन्दः श्री बटुक भैरवो देवता मम बटुक भैरव प्रसाद सिद्ध्यर्थे जपे विनियोगः। ओम पातु शिरसि नित्यं पातु ह्रीं कंठदेशके बटुकाय पातु नाभौ चापदुद्धारणाय च गुरुद्वयं लिंगमूले त्वाधारे बटुकाय च सर्वदा पातु ह्रीं बीजं बाह्यवोर्युगलमेव च षडङ्ग सहितो देवो नित्यं रक्षतु भैरवः। ओम ह्रीं बटुकाय सततं सर्वांग मम सर्वदा। ओम ह्रीं पादौ महाकालः पातु वीरासने हृदि। ओम ह्रीं कालः शिरः पातु कंठदेशे तु भैरवः। गणराट पातु जीवाय मष्टभिः शक्तिभिः सह दण्डपाणिर्गुह्यमूले भैरवी सहितस्तथा विश्वनाथः सदा पातु सर्वांगं मम सर्वदा। अन्नपूर्णा सदा पातु चांसौ रक्षतु चण्डिका। असितांग शिरः पातु ललाटं रुरु भैरवः। चण्ड भैरवः पातु वक्त्रं कंठं श्रीक्रोध भैरवः। उन्मत्त भैरवः पातु हृदयं मम सर्वदा। नाभिदेशे कपाली च लिंगे भीषण भैरवः। संहार भैरवः पातु मूलाधारं च सर्वदा। बाहुयुगमं सदा पातु भैरवो मम केवलं। हंस बीजं पातु हृदि सोऽहं रक्षतु पादयोः। प्राणापानौ समानं च उदानं व्यानमेव च रक्षन्तु द्वारमूले तु दश दिक्षु समन्ततः। प्रणवः पातु सर्वांगं लज्जा बीजं महाभये। इति श्री ब्रह्म कवचं भैरवस्य प्रकीर्तितम्। ओम ब्रह्म भैरवाय नमः। ओम ब्रह्म भैरवाय नमः।